तस्य पाठं करोमि। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्ता कौमुदीयं विरच्यते। अत्र इदानीं सूत्रमारभते। एतत्तदोः सुलोपोकोरनन्यसमासे हली इति। अत्र एतत्तदोः सुलोपः अकोः अनन्यसमासे हलि इति पदच्छेदः भवति। तत्र एतत्तदोः इत्यस्य विग्रहवाक्यं एतच्च तच्च एतत्तदौ तयोः एतत्तदोः इति षष्ठीद्विवचनान्तं पदं। सु इति तत्र सुलोपः इति समासः न जातः, तत्र भ्रमः भवति। सुः लोपः सुलोप अथवा सोः लोपः सुलोपः इति तत्र समासः सञ्जातः इति भ्रमः भवति यद्यपि, परन्तु तत्र न समासः सञ्जातः, अपि तु सु इति लुप्तषष्ठीकं पदं वर्तते। अर्थात् सोः इत्यर्थे सौत्र अर्थात् महर्षिः तथा निर्देशं कृतवान्, सु इति निर्देशं कृतवान् इति ज्ञातव्यं। कुतः इत्युक्ते तत्र पश्यतु, सुलोपः इत्यत्र समासः यदि भवति चेत् तदा किं समासः भवितुं शक्यते। सोः लोपः सुलोपः इति भवितुं शक्यते, परन्तु अत्र सोः इति लोपः इत्यत्र अन्वयः नास्ति। सापेक्षम् असमर्थवत् इति नियमः। सापेक्षम् अर्थात् अहं पूर्वमेव उक्तवान्, अनचिच इति सूत्रव्याख्यानसन्दर्भे समासः कयोः भवति इत्युक्ते समर्थपदविधिः इति सूत्रं वर्तते। अर्थात् ययोः शब्दयोः परस्पर अन्वयः वर्तते तदा परस्परसमासः भवति इति। परन्तु अत्र सोः लोपः सुलोपः इति अन्वयं वक्तुं शक्यते, परन्तु अत्र सु इत्यस्य लोपः इत्यनेन अन्वयः नास्ति, किन्तु एतत्तदोः सस्य इति। एतत्तदोः सस्य अर्थात् एतत् तद् एतयोः शब्दयोः सु इत्यस्य इति ससु इति तत्र अन्वयः वर्तते, एतत्तदोः इत्यनेन अन्वयः। अतः लोपः इत्यस्मात् अन्वयः नास्ति, तथा च तत्र सामर्थ्यम् अर्थात् परस्पर अन्वयं नास्ति इति कृत्वा असमर्थः सञ्जातः। अतः असमर्थत्वात् तत्र समासः न भवति, अपि तु लुप्तषष्ठीकं पदम् इति ज्ञातव्यं। सोः इत्यर्थे सु इति निर्देशं कृतवान् महर्षिः, अयमभिप्रायः। तथा च अनन्तरम् अकोः इत्यर्थे। अकोः इत्यस्य विग्रहवाक्यम् एवं भवति। अविद्यमानः क ययोः तौ अकौ, अविद्यमानः क ययोः तौ अकौ तयोः अकोः इति षष्ठीद्विवचनान्तं पदम्। एवम् अनन्यसमासः इत्यस्ति। न नञ्समासः अनन्यसमासः, नञः समासः नञ्समासः, न नञ्समासः अनन्यसमासः, तस्मिन् अनन्यसमासे इति सप्तम्यन्तं पदं वर्तते। हलि इति सप्तम्यन्तं पदं वर्तते। तथा च आहत्य षट्पदात्मकं सूत्रं वर्तते इदं सूत्रम्। अस्य अर्थः भवति अककारयोः एतत्तदोः यः सुः तस्य लोपः स्यात् हलि न तु नञि समासे इति। अत्र उदाहरणं पश्यामः। एष विष्णुः स शम्भुः इति। यद्यपि एषस् विष्णुः इत्यस्ति, एषस् विष्णुः इत्यवस्थायां ससविषोरुः इति ऋत्वेन अनन्तरं करवसानयोः विसर्जनीयः इति विसर्गेन च भवितव्यं, परन्तु तत्र अनेन सूत्रेण एषस् इत्यत्र एतत् शब्दस्य सुप्रत्ययः वर्तते। एवञ्च अत्र अककारः अर्थात् ककाररहितः वर्तते। एतत् शब्दः ककाररहितः वर्तते, ककाररहितः एतत् शब्दः वर्तते। एवं विष्णुः इत्यत्र तत्र वकारः हल् वर्णः विद्यते, एवञ्च अत्र
एष इत्यत्र नञ् समासः अपि न कृतः वर्तते, अतः अत्र विद्यमान एषस् इत्यत्र विद्यमान सकारस्य अनेन सूत्रेण लोपः भवति। लोपे सति एष विष्णुः इति रूपं भवति। तद्वत् सस् शम्भुः इत्यवस्थायाम् अपि अत्र एवमेव लोपः भवति इत्यभिप्रायः। अवगतमिति मन्ये। अत्र कौमुदीकारः दलकृत्यचिन्तनं करोति। दलकृत्यचिन्तनम् अर्थात् अकोः किम् इति। अकोः किम्, अकोः किम् इत्युक्ते अत्र अककारयोः अर्थात् ककाररहित एतत् शब्द तत्शब्दयोः सु इत्यस्य लोपः इति किमर्थम् इति। यदि एवं नोच्येत तर्हि एषको रुद्रः इत्यस्ति। यद्यपि अग्रे तावत् अकच् सर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रम् आगच्छति। यद्यपि अहम् अदसोमात् इति सूत्रसन्दर्भे व्याख्यानं कृतवान्। अत्र सर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रेण तत्र मध्ये अकच् इति प्रत्ययः आगच्छति। एषा इत्यत्र शकारात् अनन्तरम् अकारात् पूर्वम् एषा इत्यस्ति। तत्र शकारात् अनन्तरम् अकारात् पूर्वम् अकच् इति प्रत्ययः आगत्य एषक इति रूपं भवति। अयं शब्दः अपि एतत् शब्दः एव। तथा च एतत् शब्दः वर्तते अत्रापि एषकस् इत्यवस्थायाम् अनेन सूत्रेण यदि लोपः भवति तदा एषक रुद्रः इति अनिष्टरूपं संजायेत। अतः अत्र लोपः न इष्टः अस्माकम्। अतः किं करोति, अकोः इति वदति। अर्थात् ककाररहितस्य इति। ककाररहित एतत् शब्दः नास्ति, ककारसहितः एव वर्तते अयं शब्दः। अतः अत्र अनेन सूत्रेण लोपः न भवति। किन्तु किं भवति अत्र इत्युक्ते हषि च इति सूत्रेण उत्वं भवति, अनन्तरं गुणः भवति, एषको रुद्रः इति रूपं संजायते इत्यभिप्रायः। परन्तु अत्र एवं जिज्ञासा जायते, भोः एषक इत्यस्ति, एषक इति शब्दस्तु न एतत् शब्दः, तत्र अकच् प्रत्ययः आगतः चेत् तर्हि अन्य एव शब्दः संजातः सः। तथा च एतत् शब्दः नास्ति इति कृत्वा तत्र लोपः न भवति खलु इति चेत् तत्र काचन परिभाषा वर्तते। तन्मध्यपतितः तद्ग्रहणेनैव गृह्यते इति। तन्मध्यपतितः तद्ग्रहणेनैव अर्थात् अत्र अकच् प्रत्ययः अहम् उक्तवान् मध्ये आगच्छति प्रत्ययः। एष इत्यत्र शकारात् अनन्तरम् अकारात् पूर्वम् आगच्छति इति। तथा च मध्ये आगतः अर्थात् तन्मध्यपतितः, तत् इत्युक्ते एतत् शब्दः। तन्मध्यपतितः एतत् शब्दमध्यपतितः अकच् प्रत्ययः तद्ग्रहणेनैव अर्थात् एतत् शब्दग्रहणेनैव गृह्यते। अर्थात् अयमपि एतत् शब्दः इत्येव स्वीक्रियते। तत् कथं ज्ञायते इति चेत् अत्र अकोः इति पददानादेव ज्ञायते, अनेन ज्ञापितं वर्तते। अको यदि अकोः अर्थात् एषक इति शब्दः अन्य एव स्यादिति मन्यताम्, अन्य एव शब्दः इति मन्यताम्, तर्हि अकोः इति किमर्थं तत् अत्र वक्तव्यम्? अकोः इति पदस्य तत्र वैयर्थ्यं स्यात्। अतः अकोः इति पददानात् यदि एषक इति शब्दः अन्य एव शब्दः भवति चेत् तर्हि अकोः इति किमर्थम्? एतत् तदोः एव भवति, अकोः इति मास्तु। परन्तु अकोः इति सूत्रे उक्तवान् महर्षिः। तथा च अनेन किं ज्ञायते, अयं नियमः ज्ञायते। अर्थात् तन्मध्यपतितः तद्ग्रहणेनैव गृह्यते इति। तथा च नियमज्ञापकं वर्तते इदं पदं। तथा च अत्र एषक इति शब्दः अपि एतत् शब्दः एव भवति इति कृत्वा तत्रापि सुलोपः स्यात्, तन्मा भूदिति अत्र किं कृतवन्तः, अकोः इत्युक्तवन्तः इति ज्ञातव्यम्। अनन्तरं कृत्यचिन्तनं करोति अनन्यसमासे किम् इति। अनन्यसमासे इति किमर्थम् उच्यते इति चेत् यदि अनन्यसमासे इति न वदामः तर्हि न सः असः इति भवति। असस् शिवः इत्यवस्थायां तत्रापि सुलोपः स्यात्, परन्तु तत्र सुलोपः न इष्टः अस्माकम्। अतः तत्र लोपः न भवति, अपि तु
तत्र श्चुनाश्चुः इति सूत्रेण श्चुत्वम् आगत्य असशिवः इति रूपं सिद्ध्यति। अनन्तरं हलिकिम् इति हलिकिं यदि हलि इति न वदामः तर्हि अच्परे अपि अयं लोपः स्यात्। तर्हि एषः अत्र एषस् अत्र इत्यस्ति, एषस् अत्र इत्यत्रापि तत्र लोपः स्यात् चेत् एष अत्र इत्यत्र एषात्र इति तत्र दीर्घः अर्थात् अकसवर्णे दीर्घः आगत्य एषात्र इति अनिष्टरूपं सञ्जायेत। अतः तन्निवारणार्थं हलि इत्युक्तवन्तः। इदानीं तावत् हलि इत्युक्ते तत्र न भवति। किमर्थम् इत्युक्ते अत्र हल् वर्णे परे नास्ति, अतः अज्वर्णः अकारः वर्तते इति कृत्वा एषर् इत्यत्र अतोरोरप्लुतादप्लुते इति उत्वम् आगत्य अनन्तरम् आद्गुणः अनन्तरं यङि पूर्व यङि यङपदान्तादति इति पूर्वरूपं भवति। तथा च पूर्वरूपे सति येषोत्र इति रूपं सिद्ध्यति इत्यभिप्रायः। अवगतमिति मन्ये। अनन्तरं सूत्रं वर्तते, तत्र दलकृत्यचिन्तनम् अभवत् खलु। आम्। अनन्तरं सोचिलोपे चेत् पादपूरणम् इति। सोचिलोपे चेत् पादपूरणम् इति। अत्र सुलोपविदायकं सूत्रम् इदमपि। अत्र सोचि इत्यत्र सः इति यद्यपि लुप्तषष्टीकं पदं वर्तते तत्, अर्थात् ससः इति पदं तत्र यद्यपि तत्र षष्टी लुप्तः वर्तते। अतः तत्र कः अर्थः इत्युक्ते प्रथमान्तस्य अनुकरणम्, अर्थात् षष्टीविभक्तेः प्रथमान्ततया कृत्वा अनुकरणं कृतवन्तः ससः इति। तथा च तत्र अनुकरणमित्युक्ते सस् इत्यस्य इत्यभिप्रायः। षष्ट्याः अनुकरणं कृत्वा तस्य प्रथमा विभक्तिः विहितः। तथा च तत्र अर्थः एवं भवति, सस् इत्यस्य इत्यर्थः भवति। तथा च लुप्तषष्ट्यन्तं पदं वर्तते इति कृत्वा तत्र अनन्तरम् अचि लोपे इति सप्तम्यन्ते पदे वर्तेते। चेत् इति अव्ययं वर्तते। पादपूर्णम् इति प्रथमान्तं पदं वर्तते। तत्र पादश्चेल्लोपे सत्येव पूर्येत इति व्याख्यानं क्रियते कौमुदीकारेण। तत् कथं लभ्यते इति अनन्तरं पश्यामः। अर्थात् यत्र सुलोपे कृते पादस्य पूर्तिः भवति, सुलोपाभावे पादपूर्तिः न जायते, तत्र सुलोपः भवति इत्यर्थः। सुलोपः यत्र कृते एव पादपूर्तिः भवति तत्रैव लोपः भवति, न तु पादपूर्तिः यत्र न भवति तत्र सुलोपः न भवति इत्यभिप्रायः। तथा च अयं सूत्रार्थः भवति इदानीं कः इत्युक्ते सोचिलोपे चेत् पादपूरणं सस् इत्येतस्य सुलोपः स्यात् अचि पादश्चेल्लोपे सत्येव पूर्येत इति। अत्र पश्यतु, उदाहरणे स्फुटी भविष्यति। तत्र सेमामविड्ढि प्रवृत्तिं य ईशिषे इत्यस्ति। सेमामविड्ढि प्रवृत्तिं य ईशिषे इति। तत्र सस् इमाम् इत्यस्ति। सस् इमाम् इत्यत्र पादपूर्तये सुलोपः जातः वर्तते। अत्र प्रभृतिम् इति यावत् एकः पादः इति भ्रमः न स्यात्। प्रभृतिम् इति अर्थात् सेमामविड्ढि प्रभृतिम् इति एतावत्पर्यन्तम् एकः पादः इति भ्रमः भवति, यद्यपि तादृशभ्रमः मास्तु। किमर्थमित्युक्ते अयं न अनुष्टुप् छन्दश्लोकः, अपि तु जगतीच्छन्दः। जगतीच्छन्दः नाम द्वादशाक्षरपादाः जगतीच्छन्दः भवति। अतः अर्थात् य ईशिषे इत्यस्ति खलु, ईशिषे इति यावत् एक एव पादः वर्तते। तथा च सोऽयं जगतीच्छन्दसः वर्तते श्लोकः। अत्र स इमाम् इत्यस्ति, सस् इमाम् इति। सस् इमामविड्ढि प्रवृत्तिम् इति। तत्र यदि सस् इत्यत्र विद्यमानसकारस्य लोपः भवति चेत् तदा पादपूरणं भवति, अर्थात् द्वादशाक्षराणि भवन्ति। नो चेत् तदा किं भवति, पादपूरणं न भवति, अर्थात् तर्हि एकाक्षरम् अधिकं भवति। अतः
तत्र पादपूरणार्थं सु इत्यस्य लोपः क्रियते चेत् पादपूरणं भवति। तथा च सस् इत्यत्र सकारस्य लोपे कृते तत्र गुणः आगच्छति। कुतः? यद्यपि गुणः किमर्थम् आगच्छति इत्युक्ते इदमपि सूत्रं सपादसप्ताध्याय्यां विद्यते, अतः असिद्धत्वं नास्ति। अतः अत्र गुणः आगत्य सेमामविड्डि प्रभृतिं य ईशिषे इति रूपं भवति इत्यभिप्रायः। अत्र वामनः इति कश्चन ऋषिः, वामनः इति, सः किं वदति इत्युक्ते वामन ऋषिः ऋक्पाद एव गृह्यते इति। अर्थात् अत्र ऋक्पाद एव गृह्यते इति वामनः वामनः एवं वदति, परन्तु ऋक्पाद इत्युक्ते ऋग्वेदे एव अयं लोपः भवति नान्यत्र इति वामनस्य मतं, वामन ऋषेः मतं वर्तते। परन्तु अन्येषां मते तावत्, अन्येषां मते अर्थात् वामनमते पादशब्देन ऋक्पादः एव गृह्यते इति, किन्तु अन्येषां सर्वेषां मतेन अविशेषात् अत्र पादपूरणम् इति तत्र केवलं पादशब्दः उक्तः वर्तते। अतः ऋक्पादो वा श्लोकपादो वा इत्यादिकं नास्ति तत्र। अतः अविशेषात् श्लोकपादः अपि गृह्यते इति सर्वेषां मतं वर्तते। अत एव तत्र सैषदाशरथी रामः, अत्रापि पश्यतु अयं श्लोकः अनुष्टुप् छन्दश्लोकः, तथा च सैषदाशरथी रामः इत्यत्र सस् एष इत्यस्ति। यदि तत्र लोपः क्रियते चेत् पादपूर्णं भवति। सस् इत्यत्र लोपे सति वृद्धिः आगत्य सैष इति भवति। यदि लोपः न भवति तर्हि सशेष सशेष दाशरथी रामः, तर्हि पादपूर्णं न भवति। सशेष नवाक्षराणि भवन्ति। अतः अनुष्टुप् छन्दसि अष्टाक्षराण्येव खलु भवन्ति। अतः तत्र लोपः क्रियते चेत् तदा वृद्धिः आगत्य सै श द श र थि रा मः इति अष्टाक्षराणि भवन्ति। अतः तत्र पादपूर्णं भवति, सुलोपः जातः वर्तते इति। अत्र लोपे चेत् इति किम्? तत्र पृच्छति लोपे चेदिति किम् इति। स इच्छेति इति, स इच्छेति इति प्रत्युदाहरणं। अर्थात् तत्र लोपे चेत् इति किमर्थम् इत्युक्ते स इच्छेति, स एव मुक्त्वा इत्यादि प्रत्युदाहरणम्। अत्र अयमाशयः वर्तते यत् यत्र लोपे सति पादपूर्तिः भवति तत्रैव लोपः जायते, यत्र च लोपे सति पादपूर्तिः न भवति तत्र सुलोपः अनेन न जायते इत्यभिप्रायः। स एव मुक्त्वा इत्यत्र यदि अनेन सूत्रेण सुलोपः क्रियते तदा अयं लोपः शाष्टः सञ्जातः। अर्थात् सपादसप्ताध्याय्यां विद्यमान अनेन सूत्रेण सञ्जातः वर्तते। अनेन सूत्रेण यदि लोपः भवति चेत् तदा शाष्टः भवति चेत् अतः तत्र वृद्धिरेचि इति वृद्धिः आगत्य सैव मुक्त्वा इति स्यात्। सैव मुक्त्वा इति। तथा च वृद्धिः यदि प्राप्नोति, वृद्धौ कृतायां पादपूर्तिः न भवेत्। यदि च अनेन सुलोपः न क्रियते तदा सस् एव मुक्त्वा इत्यत्र ससजुषोरुः इति सूत्रेण ऋत्वे भो भगो इति यत्वे लोपशाकल्यस्य इत्यनेन लोपः भवति। अयं लोपः त्रिपादीसूत्रविहितत्वात् वृद्धिरेचि इति सूत्रदृष्ट्या असिद्धः वर्तते। अतः पुनरत्र वृद्धिः न भवति इत्यर्थः। तेन पादपूर्तिः जायते। अतः तत्रैव सुलोपः भवति यत्र लोपे सति पादपूर्तिः भवति। अत्र लोप अभावे एव पादपूर्तिः भवति। सैष कुत्र स एव मुक्त्वा इत्यादि किमपि वर्तते तत्र श्लोकं न स्मरामि, व्याख्याने वर्तते चेत् तत्र पश्यन्तु। तथा च अत्र किं भवति, स एव मुक्त्वा इत्यादिषु पादपूर्णं भवति लोपे सत्येव, परन्तु अनेन सूत्रेण लोपे सति पादपूर्णं न भवति, किन्तु अन्यसूत्रेण लोपशाकल्यस्य इति सूत्रेण
तत्र लोपः क्रियते, यदि अनेन सूत्रेण क्रियते चेत् तत्र वृद्धिः स्यात्, तदा पादपूर्णं न भवति। अतः लोपे सति पादपूर्णं भवति चेत् अनेन सूत्रेण भवति, परन्तु अत्र अनेन सूत्रेण लोपाभावेपि पादपूर्णं भवति इति कृत्वा अत्र अनेन सूत्रेण लोपः न भवति, किन्तु अन्यसूत्रेण लोपः भवति, तत्र सन्धिः अपि न भवति इत्यभिप्रायः। अवगतमिति मन्ये। अनन्तरं विद्यते किमिति लोपे चेदिति किं स इक्षेति स एव मुक्त्वा अनन्तरं सत्येव इत्यवधारणं तु। अत्र यद्यपि सत्येव इति अवधारणम् अर्थात् एव इति सोचि लोपे चेत् पादपूर्णम् इति सूत्रे एव इत्यादि अवधारण अर्थबोधक पदं नास्ति, परन्तु तत्र लिखितं वर्तते। अतः कौमुदीकारः अस्य समाधानं ददति। पादश्चेल्लोपे सत्येव पूर्येत इति अत्र सत्येव पूर्येत इति अवधारणतया व्याख्यानं कुतः लब्धम् इति अत्र एवं जिज्ञासायां तत्रैव कथयति। सत्येव इत्यवधारणं तु षष्छन्दसि बहुलम् इति पूर्वसूत्रात्। इतः पूर्वसूत्रं वर्तते षष्छन्दसि बहुलम् इति। अत्र पूर्वसूत्रात् बहुलग्रहणम् अनुवृत्तिः क्रियते। बहुलस्य बहुल इति पदस्य ग्रहणम् अनुवृत्तिः क्रियते। तथा च अनुवृत्त्या तावत् अत्र किं पादश्चेल्लोपे सत्येव इत्यर्थः लभ्यते। तत्र बहुलग्रहणात् तादृशार्थः कथं लभ्यते इत्यादिकं तावत् पूर्वमेव उक्तं वर्तते। बहुलग्रहणस्य सामर्थ्यं तावत् वर्तते। किमर्थमित्युक्ते बहुलग्रहणस्य क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचिद्विभाषा क्वचिदन्यदैव बहुलग्रहणमहिमा तावत् असदृशं वर्तते, असदृशा महिमा वर्तते। अतः बहुल इति ग्रहणे तावत् क्वचित् प्रवृत्तिः भवति, कुत्र प्रवृत्तिः भवति क्वचित् अप्रवृत्तिः, प्रवृत्तिरेव न भवति, क्वचित् विभाषा भवति, क्वचित् अन्यदेव इति। अन्यदेव इत्युक्ते तत्र अस्य उदाहरणम् एतद् भवति। लोपश्चेत् सत्येव पूर्येत इति सूत्रार्थः लभ्यते इति अवधारणार्थकत्वं लभ्यते इति। तथा च लोपश्चेत् सत्येव पूर्येत इति अर्थात् यत्र लोपं विना पादपूर्णं भवति तत्र लोपः न भवति इति। अत एव पश्यन्तु तत्र सोहमाजन्मशुद्धानाम् इत्यस्ति। यद्यपि सोहमाजन्मशुद्धानाम् इत्यत्र लोपे अपि पादपूर्णं भवति, लोपाभावेपि पादपूर्णं भवति। कथमित्युक्ते पश्यन्तु, सस् तत्र वर्तते सस् अहमाजन्मशुद्धानाम् इति। सस् इत्यत्र सकारस्य लोपः भवति इति मन्यताम्। सकारस्य अनेनैव सूत्रेण लोपः भवति इति मन्यताम्। यदि लोपः भवति चेत् तदा किं भवति, स अहम् इति भवति। तत्र अनेन सूत्रेण भवति चेत् शाष्टं भवति इदं सूत्रं, लोपशास्त्रं शाष्टं सूत्रं। तथा च तत्र अकस्सवर्णे दीर्घः इति दीर्घः आगच्छति चेत् साहमाजन्मशुद्धानां पादपूर्णं भवत्येव। तथा च पादपूर्णं भवति इति कृत्वा तत्र लोपः भवति, लोपाभावे अपि पादपूर्णं भवति। तत् कथमित्येत् पश्यन्तु, सस् इत्यत्र किं भवति, ससविषोरुः इति ऋत्वं भवति, ऋत्वानन्तरम् अत्र उत्वं भवति, अतोरोरप्लुतादप्लुते इति। उत्वे सति गुणः भवति, आद्गुणः इति, सो इति भवति। अनन्तरं यङ्गपदान्तादति पूर्वरूपं भवति चेत् सोहमाजन्मशुद्धानां, तत्रापि पादपूर्तिः भवति। तथा च यत्र लोपे सत्येव पादपूर्तिः भवति तत्रैव लोपः भवति। यदा तु लोपाभावेपि पादपूर्तिः भवति तदा लोपः अनेन सूत्रेण न भवति। अतः अनेन सूत्रेण अत्र सोहमाजन्मशुद्धानाम् इत्यत्र लोपः न भवति इत्यभिप्रायः। अवगतं वा? हाँ। तथा च इति स्वादिसन्धिप्रकरणम् इति। एवं स्वादिसन्धिप्रकरणं समाप्तं वर्तते अत्र। अनन्तरं मम किञ्चित् ग्रन्थलेखनं विद्यते, अतः सप्ताहपर्यन्तं पाठः नास्ति एवं। परन्तु भवन्तः पठन्तु, परीक्षां तावत् करोम्येव। पाठः नास्ति इति मत्वा परीक्षा अपि नास्ति इति न चिन्तनीयं। तत्र पाठः नास्ति परन्तु परीक्षां तावत् करोमि।
स्वादिप्रकरणम् आदितः अन्तिमपर्यन्तं परीक्षार्थं विषयः भवति। अवगतं वा? एवं